श्री गुरुभ्यो नमः श्रीमते निगमांत महादेशिकाय नमः श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांत आचार्य वरियों में सन्निधत्तां सदा हृदि श्री वेदांत देशिक वर्यैहि विरचित रघुवीर गद्याख्ये रामायणे मंगलश्लोकोऽयं जयत्याश्रित संत्रास ध्वांत विध्वंसनोदयः प्रभावान् सीतया देव्या परम व्योम भास्कर पदच्छेदः जयति आश्रित संत्रास ध्वांत विध्वंसन उदयः प्रभावान् सीतया देव्या परम व्योम भास्कर अन्वयः आश्रित संत्रास ध्वांत विध्वंसनोदयः प्रभावान् परम व्योम भास्कर सीतया देव्या जयति प्रतिपदार्थः आश्रित संत्रास ध्वांत विध्वंसनोदयः इति एकमेव पदम् तत्र आश्रित संत्रास ध्वांत विध्वंसन उदयः इति पदानि सन्ति तत्र आश्रितः अर्थात् शरणागताः संत्रास इत्यस्य पीडिताः बाधिताः इत्यर्थः ध्वांतं नाम अंधकारः अथवा तमः विध्वंसनं नाम नाशः उदयः आविर्भावः एवमाहत्य आश्रित संत्रास ध्वांत विध्वंसनोदयः इत्यस्य अर्थः संत्रस्तानां आश्रितजनानां तमः नाशयितुं समुत्पन्नः अयं श्रीरामः इत्यर्थः प्रभावान् इत्यस्य प्रभा यस्य अस्ति इति सः प्रभावान् यथा शक्तिरस्ति इति शक्तिमान् भवति तद्वत् मतुप्रत्ययः सीतया देव्या स्वपत्न्या सह इत्यर्थः परमव्योमभास्करः परमपदस्य वैकुण्ठस्य सूर्य इव प्रतीयमानः इत्यर्थः जयति इत्युक्ते विराजते इत्यर्थः अत्र तात्पर्यम् संसारपीडया संत्रस्ताः ये आश्रितजनाः सन्ति अर्थात् भगवतः हरेः भक्ताः तेषां ध्वान्तं ध्वान्तम् इत्युक्तौ अन्धकारः अथवा तमः तं दूरीकृत्य यथा भास्करः आकाशे प्रकाशमाणस्सन् प्रभावान् वा तेजोवान् वा भवति तद्वत् अयमपि रघुवीरः स्वपत्न्या सीतया देव्या सह जयति अर्थात् विराजते इत्यर्थः अत्र जयति इति शब्दः मङ्गलार्थं स्थापितः जयति ग्रन्थस्य आरम्भः मङ्गलशब्देन भवतु इति धिया जयति इति शब्दस्य प्रयोगः आदौ दृश्यते अन्येषु शास्त्रेषु काव्येषु वा पश्यामः तत्रापि अस्माकं पूर्वजैः एषा परम्परा अवलम्बिता वर्तते ग्रन्थारम्भसमये मङ्गलश्लोकः तत्रापि पुनः आदिमः शब्दः मङ्गलमयः स्यात् इति काचित् परम्परा उदाहरणरूपेण पाणिनेः व्याकरणशास्त्रं पश्यामश्चेत् तत्रापि सूत्रारम्भः वृद्धिरादयीच् इति सूत्रेणैव क्रियते तत्रापि वृद्धिशब्दः मङ्गलार्थं स्थापितः एवमेव अन्येषु शास्त्रेषु वा पुराणग्रन्थेषु वा वयं पश्यामश्चेत् यथा भगवद्गीता अस्ति तत्रापि अथ प्रथमोऽध्यायः इति आरभ्यते अत्र अथशब्दः मङ्गलार्थं स्थापितः अत्र द्वितीयपादे अन्यः कश्चन विशेषो वर्तते प्रभावान् सीतया देव्या परमव्योमभास्करः इति यदस्ति तत्र रामस्य उपमाननं भगवता सूर्येण सह एवञ्च सीतायाः उपमाननं
सूर्यस्य प्रभा या वर्तते तया सह च कृतमस्ति. अत्र विशेषद्वयम् उपमान उपमेययोः लिंगसाम्यं वर्तते. यथा रामः पुल्लिङ्गः, भास्करः सूर्यः पुल्लिङ्गः, एवमेव सीता स्त्रीलिङ्गे वर्तते, सूर्यस्य प्रभाशब्दोऽपि स्त्रीलिङ्गे वर्तते. इतोपि अन्यः कश्चन विशेषः महावीरवैभवम् इति स्तोत्रग्रन्थः श्रीवाल्मीकिविरचित श्रीमद् रामायणम् अनुकरोति. अत्रैव मङ्गलश्लोके एकं प्रमाणं दृश्यते अस्य. प्रभावान् सीतया देव्या परमव्योमभास्करः इति यदुक्तं, तत्र उपमानम् उपमेयम् इति विषयद्वयमपि साक्षात् श्रीमद् रामायणात् स्वीकृतः इति एकया रीत्या वक्तुं शक्यते. यतोहि श्लोकद्वयम् अत्र वक्तुं शक्यते. प्रथमः श्लोकः देव्याः सीतायाः वचनमिदं सुन्दरकाण्डे एकविंशतितम सर्गे पञ्चदशतम श्लोकः इत्थं वर्तते. अत्र प्रसङ्गः हनुमान् सीता इत्यनयोः सम्भाषणं सुन्दरकाण्डे. श्लोकः शक्या लोभयितुं नाहमैश्वर्येण धनेन वा अनन्या राघवेणाहं भास्करेण प्रभायथ. अत्रापि उपमानं भास्करेण सह रामस्य, भास्करस्य प्रभा या वर्तते तया सह सीतायाः उपमानञ्च दृश्यते. एवमेव युद्धकाण्डेपि सीतायाः अग्निप्रवेशसमये श्रीरामस्य वचनमिदं श्लोकः इत्थं वर्तते. अयं श्लोकः युद्धकाण्डे अष्टादशाधिकशततमसर्गे ऊनविंशतितमश्लोकः. नेयमर्हति चैश्वर्यं रावणान्तःपुरेशुभा अनन्या हि मया सीता भास्करेण प्रभा यथा. अत्रापि भास्करस्य तद्गतप्रभायाः वर्णनं स्वेन सह स्वपत्न्या सीतया सह करोति स्वयं रामः इति अन्यः कश्चन विशेषः अत्र. यथा पूर्वमुक्तं महावीरवैभवं श्रीमद् रामायणम् अनुकरोति इति. श्रीवाल्मीकिविरचित श्रीमद् रामायणे षट् काण्डानि सन्ति. बालकाण्डम्, अयोध्याकाण्डम्, अरण्यकाण्डम्, किष्किन्धाकाण्डम्, सुन्दरकाण्डम्, युद्धकाण्डमिति. अत्रापि महावीरवैभवे षट् काण्डानां प्रसङ्गः दृश्यते. प्रत्येकं काण्डे मुख्यघट्टान् स्वीकृत्य तद्घट्टं परिलक्ष्य गद्यानि वाक्यानि विरचितानि. यथा उदाहरणरूपेण बालकाण्डं पश्यामश्चेत् अत्र मुख्यघट्टाः इति पञ्चघट्टाः अस्माभिः वर्णयितुं शक्यते. आदौ रावणपीडितदेवतानां वैकुण्ठगमनं, हरिमुद्दिश्य तेषां प्रार्थना, रामावतारनिर्णयः इति प्रथमः घट्टः. द्वितीयस्तावत् गुरोः विश्वामित्रस्य आगमनं, तस्य आज्ञानुसारेण राक्षससंहारः. तृतीयः अहल्याशापविमोचनं. चतुर्थः मिथिलानगरप्रस्थानं, शिवधनुर्भङ्गः. पञ्चमः परशुरामगर्वभङ्गः इति. अग्रिमभागः बालकाण्डात् आरभ्यते. कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः. स्वस्ति.